श्री गौरी अष्टोत्तर शतनामावली प्रारम्भः। ॐ गौर्यै नमः। ॐ महेश्वरप्रियायै नमः। ॐ गिरिपुत्रे नमः। ॐ शिखवाहिन्यै नमः। ॐ शिवान्वितायै नमः। ॐ शुभदायै नमः। ॐ शुभाङ्ग्यै नमः। ॐ शुभलक्षणायै नमः। ॐ पद्महस्तायै नमः। ॐ पद्मनेत्रायै नमः। ॐ पद्मनाभप्रियायै नमः। ॐ पद्मगर्भायै नमः। ॐ पद्मवासिन्यै नमः। ॐ पद्ममुख्यै नमः। ॐ पद्ममालधरायै नमः। ॐ पद्मासनस्थायै नमः। ॐ पद्मपादायै नमः। ॐ परात्परायै नमः। ॐ पावनायै नमः। ॐ पुण्यदायै नमः। ॐ पुण्यलक्षणायै नमः। ॐ प्रियकरायै नमः। ॐ प्रणवार्तायै नमः। ॐ परमेश्वरवल्लभायै नमः। ॐ शक्तिस्वरूपिण्यै नमः। ॐ शान्तायै नमः। ॐ शान्तिदायिन्यै नमः। ॐ मङ्गलकरायै नमः। ॐ मायिन्यै नमः। ॐ महामायायै नमः। ॐ मायामोहिन्यै नमः। ॐ मानवातीतायै नमः। ॐ मायिन्यै नमः। ॐ मृणालगात्रायै नमः। ॐ मेघवर्णायै नमः। ॐ महेश्वर्यै नमः। ॐ महादेव्यै नमः। ॐ मुकुन्दप्रियायै नमः। ॐ भवान्यै नमः। ॐ भवमोक्षदायै नमः। ॐ भवबन्धविमोचिन्यै नमः। ॐ भद्रायै नमः। ॐ भद्रकाल्यै नमः। ॐ भक्तार्तिहारिण्यै नमः। ॐ भक्तसौभाग्यदायिन्यै नमः। ॐ देव्यै नमः। ॐ दयायै नमः। ॐ दयानिधये नमः। ॐ दुर्गायै नमः। ॐ दुरितनाशिन्यै नमः। ॐ दयामयै नमः। ॐ धर्मनिलयायै नमः। ॐ धर्मधारिण्यै नमः। ॐ धात्रे नमः। ॐ धातृरूपिण्यै नमः। ॐ चामुण्डायै नमः। ॐ चण्डिकायै नमः। ॐ चारुरूपायै नमः। ॐ चन्द्रिकायै नमः। ॐ चन्द्रवदनायै नमः। ॐ चन्द्रहासायै नमः। ॐ चारुचन्द्रायै नमः। ॐ जगत्पूज्यायै नमः। ॐ जगदात्रे नमः। ॐ जगन्मातृश्चयै नमः। ॐ जगत्प्रियायै नमः। ॐ जगन्नियन्त्रिण्यै नमः। ॐ त्रिलोकेश्वर्यै नमः। ॐ त्रिकालज्ञायै नमः। ॐ त्रिपुरेश्वर्यै नमः। ॐ त्रयीतमायै नमः। ॐ त्रिशक्त्यै नमः। ॐ त्रिनेत्रायै नमः। ॐ त्रिपुरसुन्दर्यै नमः। ॐ त्रिगुणात्मिकायै नमः। ॐ तुलास्वरूपायै नमः। ॐ तपोमयै नमः। ॐ तपस्विन्यै नमः। ॐ तेजोमयै नमः। ॐ तेजस्विन्यै नमः। ॐ त्र्यम्बकायै नमः। ॐ सत्यस्वरूपायै नमः। ॐ सत्यस्वरूपिण्यै नमः। ॐ सत्यमये नमः। ॐ सत्यसन्धायै नमः। ॐ सत्यवते नमः। ॐ संयतायै नमः। ॐ सन्तोषिण्यै नमः। ॐ सर्वमङ्गलायै नमः। ॐ सर्वभूतहितप्रदायै नमः। ॐ सर्वरक्षकरायै नमः। ॐ सर्वेश्वर्यै नमः। ॐ सर्वज्ञायै नमः। ॐ सर्वशक्तिमये नमः। ॐ सर्वेश्वर्यै नमः। ॐ सर्वमनोज्ञायै नमः। ॐ सौभाग्यदायिन्यै नमः। ॐ शिवकामिन्यै नमः। ॐ शिवज्ञानप्रदायिन्यै नमः। ॐ शुभदृष्ट्यै नमः। ॐ शान्तिनिध्यै नमः। ॐ शान्तिदायिन्यै नमः। ॐ श्रीमत्यै नमः। ॐ श्रीदेव्यै नमः। ॐ श्रीगौर्यै नमः। ॐ श्रीपार्वत्यै नमः। ॐ श्रीशिवप्रियायै नमः। ॐ श्रीमङ्गलदायिन्यै नमः। ॐ शान्ति शान्ति शान्तिः। శ్రీ గౌరీ అష్టోత్తర శతనామావళి సంపూర్ణం.